सम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सुमुखश्चैकदन्तस्य कपिलो गजकन्यका लम्बोदरस्य विकटो विघ्नराजगणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजा षोडशैतानि नामानि एप्पडे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुदासुरैः सर्वविघ्नहर तस्मै श्रीमन्महागणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, शुचिप्रगन्धराभ्यां नमः, अनन्तदेवशिष्टाभ्यां नमः, श्रीसीतारामाभ्यां नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, नगरदेवताभ्यो नमः, स्थानदेवताभ्यो नमः। एतद् कर्मानुष्ठान प्रतिष्ठापन प्रधान देवता श्री दुर्गा भवानी देवताभ्यो नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। आचम्य प्राणान्